अचिंत्य व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम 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 श्री राम जय राम। ओम हम हनुमते नमः। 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 ओम हम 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 हनुमते नमः। सर्वेभ्यो नमो नमः। अयि भो मित्राणि, अस्माकं चर्चा यत्र चलति तत् स्पष्टाधिकारे अस्माभिः ये विषयाः हयस्तनदिनपर्यन्तं पठिताः ते विषयाः वर्तन्ते। तेषु विषयेषु वर्तन्ते तर्हि ग्रहाणां गतिकारकाः पूर्वापरा कारकश्च के भवन्ति तत्र विशेषः ग्रहाणां स्वरूपे विशेषः कः अस्ति। तर्हि स्वरूपेषु विशेषत्वात् किं किं प्रभावः तत्र भवति तद्विषये अपि तत्र चर्चा जाता। तर्हि एवमेव क्रान्तिज्या मानं किं स्यात्, क्रान्तिज्यायाः मानस्य साधनाय कः क्रमः तत्र अनुपाल्यते तद्विषये चर्चा अत्र हयस्तनदिनपर्यन्तम् अस्माभिः जाता। तर्हि सूर्यस्य ज्ञानेन कथं दिनरात्रेश्च माने ह्रासः वृद्धिश्च भवितुमर्हन्ति तद्विषये अस्माकं चर्चा जाता। अद्य तस्मिन् विषये यथा परमाक्रांति भवति 24 अंशानां। परमाक्रांति माने कथम उत्कर्मज्यायाः मानं ज्ञायते। परमाक्रांति माने कथम क्रांतिज्या मानम् अस्माभिः ज्ञायते। कथम क्रांतिज्यायाः मानं प्राप्य उत्कर्मज्यायाः मानमपि कथम ज्ञायते तद्विषये अपि किञ्चित् अद्य ब्रवीमि। इतोपि क्रांतिज्यायाः मानं तु प्राप्तं, परन्तु यदि क्रांतिज्या अस्ति तदा तस्य चापः कः, तस्य आनयनं यदि क्रियते चेत् तदा कथं तस्य आनयनं भवति इत्यस्मिन् विषये अद्य चर्चा अस्माभिः करणीयम्। यतोहि अयि भो मित्राणि, सामान्यतया यदि चापः अस्ति तस्यां चापे तर्हि ज्यामानं कथं भवति तद् सामान्यतया अस्माभिः ज्ञातुं शक्यते। यथा हयस्तनदिने अपि अस्माभिः पठितं। तर्हि तद्विषयकं चर्चा हयस्तनदिने कृता। अत्र पश्यन्तु, एकवारम् उपस्थापयामि।
अत्र पश्यन्तु। ह्यस्तन दिने अस्माभिः किं कृतम्? ह्यस्तन दिने अस्माभिः चापमानम् अस्ति। ज्यामानं कथं साध्यते? यथा चापः भवति। चापः चापः नाम परम क्रान्तेः चापः। परम क्रांति भवति 24 अंशानाम्। तर्हि षष्ठीभिः संगुण्य तदा भवति एतावत् 18 कलामितानि मानम्। क्षमामि, 24 अधिक 14 कलामितं मानं भवति एकस्मिन् क्रान्तिज्यामाने। अत्र पश्यन्तु, एतस्मिन् माने कथं ज्यामानं ज्ञायते? तदा एतस्यां संख्यायां प्रथम चापस्य यद् मानं भवति ततः विभज्यते। ततः विभज्यते सति भागफलत्वेन चत्वारः षट् संख्या आयाति। षट् नाम षट् चापः व्यतीताः। षट् चापः व्यतीताः। षट्तमी चापे ज्यामानं भवति 15 कलामितम्। तर्हि चापस्य मानं भवति, चापस्य मानं किं भवति? चापस्य मानं भवति 50 अधिक 1300। एतद् भवति चापमानम्। अस्मिन् चापमाने ज्या भवति 15 कलामितम्। एवमेव 90 शेषत्वेन लभ्यते। 90 कला शेषत्वेन लभ्यते। शेषत्वेन 90 कला लभ्यते। तदा एतावत् माने षष्ठी चापमाने 15 कला चापमानं भवति। एतस्यां चापमाने एतद् भवति ज्यामानम्। तदा इतः अग्रे या चाप वर्तते, अग्रे यः चाप वर्तते, सप्तमी चापः यः भवति, सप्तमी चापः यः भवति तस्यां मानं किं स्यात्? तदा भवति ज्यामानं भवति, ततः किञ्चित् अधिकं मानं भवति। तर्हि चापमानं किम् अस्ति? तदा तत्र चापमानम् अस्ति एतावत्। यतोहि 25+200 इत्यस्मिन् योजनेन एतत् संख्या अस्ति। अत्र पश्यन्तु, षट् चापाः गताः। षट् चापेषु कलात्मक मानं भवति 50 अधिक 13 कलामितम्। एतस्मिन् कलात्मक चापमाने 15 अधिक 13 कलामितं भवति ज्यामानम्। एतद् ज्या भवति। एतस्य चापस्य ज्या एतद् भवति। अत्र पश्यन्तु, अनयोः यदि अन्तं क्रियते चेत् तदा 25 कलात्मक। अत्र षष्ठी चापे 25 कलायाः अन्तरं भवति चाप ज्यामानयोः इति ध्यातव्यम्। अत्र अस्मिन् विषये अपि ध्यानं देयम्। अत्र अपि पश्यतु, अत्र भवति सप्तमी चापः।
सप्तमी चापः तु अग्रिम चापः अस्ति, अतः एतस्य संज्ञा दीयते अग्रिम चापः। अग्रिम चापः एतद् भवति गत चापः। गत चापः अग्रिम चापः। गत चापे किं प्राप्तं? गतज्या प्राप्तं। यतो हि ज्या भवति एतत् गतज्या। गत चापे गतज्या प्राप्तम्। अग्रिम चापे अग्रिम ज्या प्राप्तम्। अग्रिम नाम गम्य अपि तस्य नाम भवति। यत्र गन्तव्यं वर्तते गम्य च ज्या। गम्य ज्या गम्य ज्या गत ज्या गतज्या। अत्र गतज्या गम्यज्या अनयोः ज्ञानम् अत्र अस्माभिः प्राप्तम्। अनयोः ज्ञानेन गतगम्यान्तरं कर्तव्यम्। अत्र गम्यान्तरं गम्यज्या गम्यज्या भवति 20+200 कलामितम्। गतज्या भवति 15 कलाधिक 13 कलामितं मानम्। गतगम्यान्तरं भवति गतगम्यान्तरं 5 कला अधिक 200। एतद् भवति गतगम्यान्तरम्। अत्र पुनः एकवारं पश्यन्तु। परम क्रांतिज्यामानं भवति 24 अंशात्मकम्। एतस्मिन् 24 अंशात्मके परम क्रांति माने षष्ठी भी संगुण्य 40 अधिक 14 कलात्मकं चापमानं भवति। चापमानं नाम परम क्रांतेः चापः। परम क्रांते चापः तु अत्र अस्माभिः प्राप्तः। एतस्यां परम चापमाने कियत् ज्यामानं भवति इत्यस्य साधनं भवति। ज्या का तस्य साधनम् अत्र अस्माभिः क्रियते। तथा एतस्य सूत्रं स्थापनीयं। किं भवति तद् सूत्रं? सूत्रं भवति सर्वादौ चापस्य कलात्मकमानं क्रियते। कलात्मकमानं तु कृतम्। अस्मिन् कलात्मके माने प्रथम चापस्य विभज्यते। प्रथम चापमानं भवति राशिलिप्ताष्टमो भागः। राशिलिप्ताष्टमो भागः प्रथम ज्यार्थम् उच्यते। प्रथम ज्या तस्य संज्ञा भवति। प्रथमे चापमाने चाप ज्यामानयोः अन्तरं नास्ति। अतः यथा प्रथम चापस्य मानं किमस्ति? प्रथम चापस्य मानं किमस्ति? प्रथम चापस्य मानमस्ति प्रथम चापस्य मानं किमस्ति? 25+200। ज्यामानं ज्यायाः मानं तावदेव। अतः प्रथम चापमानं ज्यामानयोः अभेदः अस्ति। अनयोः मध्ये अभेदः नाम अनयोः अन्तरं नास्ति। अर्थात् अत्र चापः सरलरेखावत् दृश्यते। अत्र तिरश्चीनता चापे
न दृश्यते। शाकलस्य वचनमपि अस्मिन् विषये अस्ति। तेषां वचनमस्ति वृत्तस्य षण्णवत्यंशो भागः, वृत्तस्य षण्णवत्यंशो भागः दण्डवत् इति उच्यते। दण्डवत् उच्यते। वृत्तस्य षण्णवत्यंशो भागः दण्डवत् उच्यते। सरलरेखारूपेण उच्यते। तत्र वृत्तस्य यदि षण्णवत्यंशः भागः क्रियते तदा भवति पञ्चविंशत्याधिकद्विशतं कलामितं। तस्मिन् कलात्मके माने ज्यामानमपि तद्वत् एव। किमर्थं? यतोहि दण्डवत् दृश्यते। तत्र चापः यदि वृत्तस्य षण्णवत्यंशो भागः क्रियते तदा चाप ज्या अनयोः मानयोः अभेदः। तत्र दण्डवत् तस्य चापस्य दर्शनं भवति। सरल रेखावत् तस्य तत्र तिरश्चीनता तदा न आरभ्यते। यतोहि द्वितीय चापस्य मानं भवति 50 अधिक 400। तदा द्वितीय चापस्य मानं किमस्ति? 450। ज्यामानं किमस्ति? तदा 449 कलामितम्। अत्र पश्यन्तु, अत्र एककलायाः अन्तरम्। अत्र द्वितीय चापमाने कश्चन तिरश्चीनता वक्राकार स्थिति अत्र आरभ्यते, न तु प्रथमे चापमाने। द्वितीय चापमाने अपि अधिकांश भागे चापस्य दर्शनं न भवति। चापस्य दर्शनं तु भवति, परन्तु ज्या चापयोः अन्तरं न दृश्यते। अत्र किं कर्तव्यम्? एतस्य कृते को आयासः? तदा अस्मिन् विषये उच्यते यत् ज्ञातं द्वितीय चापस्य ज्यामानयोः अपि दर्शनं कृतम्। अत्र षष्ठी चापस्य मानं किम्? षष्ठी चापस्य मानम् अत्र पूर्वमेव मया लिखितं। 50 अधिक 1300 कलामितं मानं भवति। कलामितं मानं भवति चापस्य। तर्हि अस्मिन् चापस्य माने ज्यामानं किम् अस्ति? ज्यामानं किमस्ति? ज्यामानमस्ति 15 कला अधिक 13। अत्र अन्तरं किमस्ति? 25 कलानाम् अन्तरं चाप ज्यामानयोः इति अत्रापि ध्यानं देयम्। अत्र ह्रासः अत्र प्रथमे चाप ज्यामानयोः अन्तरमेव नास्ति। द्वितीये चाप ज्यामानयोः एककलायाः अन्तरं द्वितीय चापे। तृतीये अपि तद्वदेव। षष्ठी चापस्य मानं भवति 50 अधिक 13 कलामितम्। एतस्मिन् माने ज्यामानं भवति 15 कला अधिक 13 कलामितम् अन्तरम् अत्र अस्माभिः प्राप्तम्। एवमेव सप्तमी चापस्य मानं किम्? चापस्य मानं भवति पंचसप्तत्याधिक 15 कलामितम्। एतावत् मानं भवति चापस्य मानं, सप्तमी चापस्य मानम्। अस्मिन् सप्तमी चापमाने ज्यामानं किम्? तदा ज्यामानं किमस्ति? तदा ज्यामानं वर्तते 20 अधिक 1500 कलामितं मानमस्ति। अनयोः मध्ये अन्तरं यदि क्रियते चेत्
तदा पंचपंचाशत् कलायाः अन्तरमत्र प्राप्तम्। अत्र अंतरम प्राप्तम अनयोः मध्ये। सप्तमी सप्तमी षष्ठी अनयोः चापमानयोः अंतरम प्राप्तम। एतस्य गतचाप गम्यचाप गतचाप गम्यचाप गतगम्यचापयोः अंतरम किम? गतगम्यचापान्तरं भवति पंचविंशत्याधिक द्विशतं कलामितम्। अत्र चापे अंतरं प्राप्यते। यतो हि प्रत्येक चापस्य मानं तु समान समान समानाः। प्रत्येक चापस्य मानं तु पंचविंशत्याधिक द्विशतं मानमितं भवति। परन्तु ज्यामानं पृथक् पृथक् स्यात्। अतः पश्यन्तु, गत चाप षष्ठी चापमानं सप्तमी चापमानम् अनयोः अन्तरं क्रियते। अनयोः चापमानयोः यदि अन्तरं क्रियते तदा चापस्य अन्तरमत्र अस्माभिः प्राप्तः। तदा गतगम्यान्तरचापयोः अन्तर अस्माभिः यत्र प्राप्तं पंचविंशत्याधिकद्विशतं कलामितं, तदा एतस्मिन् माने ज्यामानं किम्? ज्यामानं किम् अस्ति? अनयोः अन्तरं क्रियते। अनयोः अन्तरेण भवति पंचकला अधिक द्विशतम्। अत्र एतावत् अन्तरम् अनयोः चापयोः मध्ये एतावत् अन्तरम् अस्मिन् षष्ठी सप्तमी चाप अन्तर्योः अन्तरं भवति पंचविंशत्याधिक द्विशतं कलामितम्। एतस्मिन् पंचविंशत्याधिक द्विशतं कलात्मके चापे तर्हि ज्यामानं किं स्यात्? तदा एतस्मिन् ज्यामानं यद् भवति तद् किं स्यात्? तद् अत्र उपस्थापितम्। तद् अन्तरं भवति षष्ठी ज्या सप्तमी ज्या। अत्र एतदन्तरं भवति गम्यान्तरम्, अर्थात गतगम्य ज्यान्तरम्। गतगम्य ज्यायाः अन्तरं भवति पंचकला अधिक द्विशतम्। गतगम्य चापान्तरं भवति पंचविंशत्याधिक द्विशतम्। तदा अत्र अस्मिन् मानयोः अत्र मानद्वयम् अत्र अस्ति। गतगम्य चापयोः अन्तरमपि अत्र अस्ति। गतगम्य ज्यामानयोः अन्तरमपि यत्र अस्माकं पार्श्वे अस्ति। यद् नास्ति तद् किमस्ति? तद् वर्तते अत्र अनयोः मध्ये नवतिकलाशेषः कुत्रचित् शेषमपि अत्र शेषशब्दः नपुंसकलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति। अतः तत्र शेषः लेखने अपि दोषः न अनुभूयमानमस्ति। अत्र नवति कलात्मक माने नवति कलात्मक चापे अर्थात सप्तमी चाप अभ्यंतरे सप्तमी चापांतर्गत नवति कला चापमानस्य ज्या किं स्यात्? तद अत्र साधनीयम्। अत्र पश्यन्तु एकवारम्। अत्र किम् अस्ति? अत्र किं कर्तव्यम्? अत्र भवति तरराशिकनुपातः। तरराशिकनुपातः कः अस्ति? अत्र तर्हि अस्ति अत्र पश्यन्तु, गतगम्यान्तरं
गतगम्य चापान्तरं भवति पंचविंशत्याधिकद्विशतं कलामितं गतगम्य ज्यान्तरं भवति पंचकला अधिकद्विशतं तदा सप्तमी चाप अभ्यन्तरे सप्तमी चापाभ्यन्तरे नवति कला चापस्य ज्याका इति साधनीयम् तदा तदा राशिक अनुपातात् तदा उपस्थाप्यते तदा स का अनुपातः गत गम्यांतर गम्य चापान्तरम पंचविंशत्याधिक इत्यस्मिन् चापान्तर चापान्तरे चापान्तरे गतगम्य चापान्तरे एतावत् कलात्मकं मानम् अस्ति तदा एतावत् चापात्मकम् अंतरं यत्र गतगम्य चापयोः मध्ये यत्र अस्ति तदा एतस्मिन् माने गतगम्यांतर ज्यामानं किं तदा भवति पंचकला अधिक भवति 200 एतद् मानमस्ति जी पंचकला अधिक 200 मानम् अत्र पश्यन्तु तदा एकस्मिन् कला चापे वा चाप माने ज्या किम तदा एतस्मिन् ज्या माने तर्हि चापस्य विभागः दीयते तदा प्रथमक्रमः अत्र द्वितीयक्रमः प्रथमक्रमे किं प्रथम नाम गत चाप गम्य चाप वस्तुतः समेषां चापानां मानं तु समानमेव अतः गतगम्य अनयोः अन्तरं कुत्रापि न दृश्यते अत्र पश्यन्तु अत्र गतगम्य चापान्तरे पंचविंशत्याधिकद्विशतं चापः यतोहि प्रत्येक चापस्य मानं तु समानौ एव भवतः समानः एव यथा प्रथम चापस्य मानं तद्वदेव द्वितीय चापस्य परन्तु यथा प्रथम चापस्य तद्वतेव द्वितीय चापस्य मानं योजनीयं संयोज्य यदमानं भवति तद् द्वितीय चापस्य यथा प्रथम चापस्य मानं भवति पंचविंशत्याधिकद्विशतं कलामितं प्रथम चापस्य मानं द्वितीय चापस्य मानं तत्र योजनीयं तावदेव प्रथम चापस्य मानम् एवमेव तृतीयस्य चापस्य मानं यदि ज्ञायते चेत् तदा एतस्मिन् माने पंचविंशत्याधिकद्विशतं योजनीयम् एवमेव पुनः क्रमशः पंचविंशत्याधिकद्विशतं क्रमशः योजनेन चतुर्विंशति चापानां मानमत्र प्राप्तं चतुर्विंशतितमी चापस्य मानं किं स्यात् चापस्य मानं भवति 450 कलामितं 5400 तावत् मानं वर्तते चतुर्विंशतितमी चापस्य मानम् अर्थात् 90 अंशानाम् अर्थात् 90 अंशानां चापात्मकं मानं वर्तते चापात्मक कलात्मक मानं वर्तते
चतुर्पञ्चाशत् कलामितम् तस्मिन् माने ज्यामानं किं स्यात् तदा तत्र त्रिज्यामानं यद् वर्तते त्रिज्यामानं नाम यथा त्रिज्या अस्माभिः कल्पितः नास्ति यत्र शास्त्रे निर्धारितः तदमानमेव तत्र स्वीकर्तव्यं तदमानं भवति अष्टत्रिंशताधिक चतुरत्रिंशत्शतं कलामितं मानं वर्तते अर्धज्यायाः मानं तर्हि अर्धज्यायाः मानं तत्र त्रिज्यायाः मानं किमर्थं तर्हि राशि 90 अंशेषु राशित्रयः त्रिषु राशेषु तर्हि ततः अधिकमपि अन्तरं शीघ्रोच्चमन्दोच्चयोः भवितुमर्हन्ति तदा केवल 90 अंशानां ज्या एव किमर्थं साध्यते यदि ग्रह मध्यम ग्रह उच्चयोः अन्तरं यदि चतुर्नाम राशीनाम् अन्तरं भवति चेत् तदा किं कर्तव्यं तदा तत्र अस्माभिः किं क्रियते तदा तस्मिन् माने 90 अंशात्मकमानं विशोध्यते वा राशित्रयः वियोज्यते तदा राशि एकः प्राप्यते तदा एकस्मिन् राशौ ये अंशाः भवन्ति 30 अंशाः 30 अंशेषु कलात्मकमानं भवति 60 संगुण्य 1800 मितं कलात्मकमानं भवति तत्र प्रथमे तत्र अंतरं भवति यथा चापमानं प्रथमे चापस्य मानं तद्वदेव प्रथम ज्यायाः मानम् एवमेव क्रमेण ज्यायाः मानम् अत्र प्राप्तम् अत्र 90 अंशात् अधिकं मानम् अस्ति अंतरं किमर्थं यतो हि चतुर्णां राशीनाम् अंशात्मकं मानं भवति 20+100 अंशात्मकं तदा 20+100 अंशात्मक माने 90 अंशात्मक मानं विशोध्यते यतो हि 90 अंशाभ्यन्तरे तयोः मध्यम ग्रह उच्चयोः अन्तरं नास्ति तेनेव द्वितीय पादे तस्य स्थितिः अस्ति द्वितीय पादे यः क्रमः निर्धार्यते तम् अनुसरणीयम् अत्रापि पश्यन्तु अत्र किमस्ति षष्ठी सप्तमी चापमानयोः अन्तरम् अस्ति 25+200 कलायां तर्हि एतावत् चापमाने ज्यामानं किं षष्ठी सप्तमी अनयोः ज्यामानयोः अन्तरं क्रियते तदा तदन्तं भवति 5कला+200 अन्तरं भवति गतगम्य ज्यामानयोः अन्तरं तदा गतगम्य चापान्तरमाने मानम् एतावत् अस्ति अस्मिन् माने गतगम्यान्तर ज्यामानं भवति 5कला+200 तदा एक कलात्मके चापमाने ज्यायाः मानं किं स्यात् तदा अयं द्वितीयः क्रमः सूत्रस्य तदा राशिकल्पातस्य प्रथम क्रमः एतद् वर्तते द्वितीय क्रमः एतद् वर्तते तृतीय क्रमः कः तदा 90 कला चापात्मके माने ज्यामानं किम् अत्र चापः अस्ति 90 कलाया रूपी चापः अस्ति परन्तु ज्यामानं नास्ति तदा 90 कलायाः मानं तु शून्यमेव यतो हि प्रथम चापस्य यद् मानम् अस्ति तद्वदेव द्वितीय चापस्य अतः अत्र अन्तरं तु 25+200 इतः न्यूनमस्ति अत्र पश्यन्तु प्रथम चापस्य मानं यद् वर्तते
तद्वद मानमेव वर्तते तस्य जायाः मानम्। अतः नवति कलात्मक चापः तु पंचविंशत्याधिक 200 एतस्य मानात् न्यूनमेव अस्ति। अतः किमर्थं नवति कलात्मक चाप माने नवति कलात्मक जामानमेव अत्र किमर्थं न स्वीक्रियते तस्य समाधानम् उपस्थापयामि। यतोहि नवति कलात्मक चापः अत्र सप्तमी चापाभ्यन्तरे तस्य स्थितिः, अर्थात एतस्य नवति कला चापस्य स्थितिः कुत्र अस्ति? सप्तमी चापाभ्यन्तरे, अर्थात षष्ठी चापमानम् एतावत्, सप्तमी चापमानम् एतावत्। यदि चापस्य मानम् एनयोः मध्ये अस्ति चेत् तदा अनुपाताय गतगम्यान्तरं षष्ठी सप्तमी चापमाने यथा षष्ठी सप्तमी जामानयोः अन्तरमति अस्ति तदेव गृहीतव्यम्। अतः तदादाशिकनुपातः अत्र अनुपालनीयम्। अत्र सप्तमी चापाभ्यन्तरे, सप्तमी चापा कुतः आरभ्यते? 50 अधिक 1300 कलामितं चापात् अधिकं मानं यदि चापस्य अस्ति, पंचसप्तत्याधिक 1500 कलात्मक चाप मानात् न्यूनम चापस्य मानम् अंतरमस्ति। अर्थात षष्ठी सप्तमी अनयोः चापयोः मध्ये यदि अंतरमस्ति चेत् तदा त्रैराशिकनुपाताय एतदन्तरमेव स्वीक्रियते। परन्तु यदि तद चापः यदि 12तः अधिकं 13तः न्यूनं स्यात् तदा 13तमी चापाभ्यन्तरे एव तद अंतरं भवति चेत् तदा तयोः 12तमी चापस्य जामानं 13तमी चापस्य जामानं यद् भवति तयोः अंतरमेव भवति तद् गणिताय। अतः अत्र ध्यानेन शनैः किमर्थं मया उपस्थापितं? यतोहि तत्र बहुवारं पिष्टपेषणस्य अत्र आवश्यकता। यतोहि ज्ञानस्य परमा गति तु पिष्टपेषणेनैव भवितुमर्हन्ति मित्राणि। यतोहि स्वल्पमाक्षरमेव गृहीतव्यं, तत्र अभ्यासेनैव भवितुम् अर्हन्ति, परन्तु तस्य कृते प्रयासः पुनः पुण्येन प्रयासः अपेक्षितः। अतः पश्यन्तु, सप्तमी चापाभ्यन्तरे, सप्तमी चापः कुतः? एतस्मात् आरभ्य एतावत् पर्यन्तं यदि चापमानम् अस्ति एव, यतोहि अत्र 40 अधिक 1400 अस्ति। अतः यतोहि एतद् मानं भवति 13-15 तः अधिकः, षष्ठी चापात् अधिकः मानं, षष्ठी मानात् अधिकं मानं, चापस्य अधिकं मानं, तर्हि सप्तमी चापस्य मानं यद् वर्तते ततः अपि अधिकं। कियद् अधिकं भवति? षष्ठी चापात् 90 कलात्मकम्। अतः 90 कलात्मक चापमाने जामानं किम्? तदा एतस्य कृते त्रैराशिकनुपातः अत्र स्थापितः। अत्र भवति संख्या, अत्र अनयोः गुणनं भवति अत्र त्रैराशिकनुपातः अत्र स्थाप्यते। अत्र विभागः दीयते। एतस्मिन् कलात्मक माने एतस्य कलात्मक मानस्य विभागः दीयते। अत्र पश्यन्तु 18450
18,450 एतस्मिन् संख्यायाम् एतस्य भागः दीयते, तदा अत्र कः अष्टवारं गच्छति। 8 5 40 carry 4, 8 2 16 4 20 carry 2, 8 2 16 और 2 18, 45 शेषत्वेन लभ्यते। तदा 0 नेयम पुनः 2 टाइम्स अत्र भवति 450। अर्थात किम अस्ति, अत्र किं प्राप्तं, 90 कलात्मक चाप माने 82 कलात्मक ज्यामानं प्राप्तं। स्पष्टम? आउट ऑफ 90 82। यस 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 सर बिल्कुल अवगत। तदा किं कर्तव्यं, तदा अस्मिन्नेव क्रमे किं कर्तव्यम्, अस्मिन्नेव क्रमे षष्टितमी चाप माने अर्थात 350 चाप माने ज्यामानमस्ति 15 कला अधिक 13 शतम। तदा सप्तमी चापाभ्यंतरे 90 कला माने 90 कला चाप माने ज्यामानं किम् 82। तदा किं भवति, 1440 कला चाप माने ज्यामानं किम् अस्ति 1397 जी। सप्तनवत्याधिक 13 कलामितं मानम् अस्ति एतस्मिन् चाप माने। एतस्मिन् 40 अधिक 14 कला चाप माने जायाः मानं किम् अस्ति, ज्यामानं किम् अस्ति 97 अधिक 13। एतत् किं वर्तते, 40 अधिक 14 कलात्मक चापमानं किम् अस्ति, एतद् वर्तते परमक्रान्तेः मानं, परमक्रान्तेः कलात्मक मानं। यतो हि परमक्रान्तेः मानं किमस्ति 24 अंशात्मकम्। 24 अंशेषु षष्ठिभिः समुन्य किमस्ति, तदा एतद्मानम् अत्र प्राप्तम्। अतः परमक्रान्तिज्यामानम् अस्ति 24 अंशात्मकम्। 24 अंशात्मक माने कलात्मक मानं भवति 40 अधिक 14 कलामितं मानं। एतस्मिन् चापात्मके परमक्रान्तेः ज्यामाने क्रान्तेः चापमाने परमक्रान्तेः ज्यामानं भवति 97 13 मितम्। अतः शास्त्रस्य पंक्ति अत्र द्रष्टव्या। शास्त्रस्य पंक्ति किमस्ति एतस्मिन् विषये, परमापकर्मज्ञातो सप्तदण्डगुणेन्दवः परम अपक्रमः नाम परम क्रांति भवति 24 अंशात्मकं भवति परम क्रांति। तस्मिन् माने कलात्मक मानं भवति 40 अधिक 14
1400 कलामितं मानं वर्तते। अतः परम क्रांति ज्यामाने परम क्रांतेः मानं क्रांति माने परम क्रांति माने इत्युक्ते परम क्रांति माने इत्युक्ते 40 अधिक 1400 कलात्मक परम क्रांति माने ज्यामानं किम् अत्र ज्यामानमत्र प्रदत्तम्। सप्तरन्ध्रगुणेन्दवः अत्र सप्त आयाति रन्ध्र नाम 9 गुण नाम 3 इन्दव नाम चन्द्रमः सप्त रन्ध्रगुणेन्दवः अत्र आगतः। तद्मानं कथम् आगतम् इति मया उपस्थापितं भो मित्राणि। एतस्य वस्तुतः एतस्य मानस्य रहस्यं किम्? एषा या स्पष्टाधिकारस्य 28 श्लोक संख्यायाः प्रथमपङ्क्तौ यत् प्रतिपादितं यत् मानं प्रदत्तं तस्य रहस्यं किम्? तद्मानं कथं साध्यते? तद् सम्बन्धी उपस्थापनं मया अत्र कृतम्। अयि भो मित्राणि, तद् सम्बन्धित अत्र तु चापमानमस्ति जायाः मानं प्राप्तं। यदि चापमानं नास्ति चेत् तदा कथं जायाः मानम्? अस्तु, अयि भो मित्राणि, यदि यदि चापमानमस्ति ज्यामानं साधनीयं तदा सक्रमः तु अत्र अस्माभिः पालितः। राइट। चापमानमस्ति ज्यामानं यदि साधनीयं तद् कथं साधनीयं तद् अस्माभिः प्राप्तं। परन्तु यदि ज्यामानम् अस्ति चेत् तदा चापः कः तद् यदि ज्ञातव्यं चेत् चापमानं दत्तं तदा उत्कलमध्यायामानं कथं साध्यते? तद् तु अस्माभिः प्राप्तमेव। परन्तु यदि ततः विरुद्ध स्थितिः वर्तते चेत्, ततः विपरीत स्थितिः वर्तते चेत्, यथा विरुद्ध स्थितिः नाम अत्र पश्यन्तु। यतो हि विपरीत स्थितिः वर्तते, अतः मम भार्यायाः यन्त्रं यद् वर्तते ततः एव करोमि, उपस्थापयामि। यतो हि अत्र नरेशेन वर्तिकायाः ज्ञानं तु प्राप्तं। वर्तिकाद्वारा नरेशस्य ज्ञानं कथं भवेत्? तद्ज्ञानाय तस्याः यन्त्रमेव मया अत्र स्वीकृतम्। अत्र पुनः पश्यन्तु एकवारं कथं तत्र सा प्रक्रिया कथं पाल्यते। या प्रक्रिया विरुद्धत्वेन भवति, विरुद्धत्वेन नाम यथा अत्र अस्माभिः क्रमः अनुपालितः तदा ततः विपरीत क्रमः कथं करणीयं तद् कथं क्रियते। अत्र एकवारं पुनः पश्यन्तु। अत्र पश्यन्तु पुनः। अत्र परम क्रांतेः मानं भवति 24,200 एतावत् मानं भवति। चापस्य मानं परम क्रांतेः मानं सूर्यस्य परम क्रांति एतावत् अस्ति। षष्टिभिः संगुण्य
चापस्य कलात्मकमानम् अस्ति 24,चतुर्दशशतं कलामितं चापमानम्। एतस्मिन् चापमाने ज्यायाः मानं किं तद् साधनीयम्। तदा एतस्मिन् चापात्मके माने 25,200 इत्यस्य विभागः दीयते। किमर्थम्? यतो हि कति चापाः व्यतीताः। प्रत्येक चापस्य मानं भवति 25,200। अतः प्रथम चापस्य यथा मानमस्ति तद्वदेव द्वितीय तृतीय एवमेव चतुर्विंशतितमी चापस्य मानं तावदेव भवति। परन्तु माने उत्तरोत्तरवृद्धिः भवति। प्रथम चापस्य भवति 25,200, द्वितीय चापस्य भवति तद्वद योजनेन 50,400। एवमेव तृतीय चापस्य मानं भवति पंचसप्तत्याधिकषड्शतम्। एवमेव यथा 25,200 क्रमशः योजनीयम्। अत्र 25,200 इत्यस्य भागः यदि यत्र दीयते परम क्रांति माने परम क्रांतेः कलात्मक माने तस्य भागः दीयते। तेन षड् भागत्वेन प्राप्तं लब्धिरूपेण षड् प्राप्तं। षड् नाम षड् चापाः व्यतीताः। षड् चापाः व्यतीता इत्युक्ते 50 कलाधिक-त्रयोदशं शतं चाप व्यतीतं। तदा एतस्मिन् षष्ठी चापस्य मानं तु ग्रन्थे लिखितमेव। ज्यामानं तु तत्र लिखितमेव। तत्र तद्मानं भवति 15 अधिक-त्रयोदशशतं कलामितं ज्यामानम् अत्र 90 शेषत्वेन लभ्यते। तदा 90 शेषात्मके माने ज्यामानं कियद् भवति? षष्ठ चापस्य मानं तु प्रदत्तं, परन्तु एक्जेक्ट मानं तत्र न प्रदत्तं। यथा अस्माभिः अपेक्षितं 24,000-चतुर्दशशतं कलामितं चापस्य ज्या अस्माभिः अभीप्सितं। तस्मिन् चापमाने ज्यामानं किं तद् साधनीयम्। अतः षष्ठी चापस्य मानं प्राप्तं। तदा यद् मानम् अत्र परम क्रांतिज्याया कलायाः भवति, परम क्रांतेः कलायाः यद् मानं वर्तते तद् मानं भवति षष्ठीतः अधिकं, सप्तमी चापतः न्यूनम्। अतः अनयोः मध्ये षष्ठी सप्तमी चापमानयोः तस्य स्थितिः। यतो हि सप्तमी चापस्य मानं भवति 75,1500 कलामितं। तस्मिन् माने ज्यामानं वर्तते 20,1500 कलामितम्। अतः गतगम्य चापयोः अन्तरं भवति 25,200। तर्हि ज्यायाः मानं वर्तते अन्योः गतगम्यान्तरं भवति 5 कला अधिक 200। एवमेव अत्र प्रथम चापस्य मानं यथा अस्ति तद्वतेव द्वितीय चापस्य यद् मानं वर्तते ततः एक कलायाः ह्रासः भूत्वा तदा ज्यायाः मानम् अर्थात् 50 अधिक-400 द्वितीय चापस्य मानं भवति। तस्मिन् चापमाने ज्यायाः मानं भवति 51 अधिक-400। तदा एवमेव षष्ठी चापस्य मानं भवति 50 अधिक-त्रयोदशशतं कलामितं चापस्य मानं भवति षष्ठी चापस्य। एवमेव सप्तमी चापस्य मानं भवति 75,500 कलामितं। तदा षष्ठी चापस्य ज्यामानं भवति 15 कलाधिकं-त्रयोदशशतं कलामितं। सप्तमी चापस्य ज्यामानं वर्तते 20,500 कलामितम्। अनयोः षष्ठी सप्तमी ज्यामानयोः अन्तरं भवति 5 कला अधिक-200। चापान्तरं षष्ठी सप्तमी चापान्तरं भवति 25,200। तदा अत्र त्रैराशिक अनुपातः अत्र अनुपाल्यते। यदि गतगम्यान्तर चापान्तरं भवति 25,200, एतस्मिन् माने गतगम्यज्या अन्तरं भवति 5 अधिक-200।
तदा एक कला चापमाने किम, तदा नवति कला चापमाने किम, एतत् तदराशिकुल्पातः। अत्र त्रयराशः अस्ति। त्रयराशे के वर्तन्ते अत्र? प्रथम त्रयराशि वर्तते चापान्तरम, द्वितीय द्वितीय राशि वर्तते गतगम्य ज्यान्तरम, तृतीय अंतरम वर्तते, तृतीय राशि वर्तते नवति कलात्मक चापमानम, चतुर्थी राशि यथा अस्माभिः साधनीयानि स कः, स राशि वर्तते नवति कलात्मक चापे ज्या, ज्या किम अस्ति, नवति कलात्मक चापात्मके माने ज्या किम अस्ति तद चतुर्थी राशि, चतुर्थी राशि अत्र साधनीयानि, अतः अयं क्रमः अस्माभिः अनुपालितः। तदा तदराशि गुणपातेन नवति कलात्मके चापमाने द्वि च्यामानम् अत्र प्राप्तम्। तदा षष्टितमी चापस्य 50 अधिक 1300 कलात्मके माने ज्यामानं 15 अधिक 1300 कलामितं तु प्राप्तमेव, शास्त्रे लिखितं, परन्तु यथा अधिकं मानं भवति तस्य मानं न लिखितम्, अतः तस्य मानम् अत्र अस्माभिः साधितं। तद्मानमपि षष्टितमी चापस्य ज्यामाने योजनीयम्। तदा यद्मानं वर्तते तद्मानं भवति 97 अधिक 1300 कलावितं मानं भवति परम क्रांतिज्यामानम्। परम क्रांतिज्यामानम् अत्र लिखितः। परम क्रांतेः मानं भवति 24 अधिक 200 अंशात्मकम्, 40 अधिक 1400 चापस्य मानं भवति, परम क्रांतेः चापस्य मानं भवति। अनेन अनेन प्रकारेण परम क्रांतिज्या किमर्थं, यतोहि सूर्यस्य परमा क्रांति भवति, सूर्यस्य परमा क्रांति भवति चतुर्विंशति अंशात्मकं, 24 अंशात्मकं सूर्यस्य परमा क्रांति। अतः परंतु सा परमा क्रांति अधुना तथा नास्ति। 23 डिग्री, तरी 23.5, अप्रोक्सीमेट हाफ, 23.5 डिग्री साम्प्रतं वर्तते प्रायः इति आधुनिकैः वैज्ञानिकैः उच्यते। परंतु यथा शास्त्रे लिखितं तदेव अनुपालनीयम्। शास्त्रे 24 अंशात्मकम् अंतरं लिखितं, तदा 24 अंशाः एव तत्र अस्माभिः गृह्यन्ते। तत्र यथा आधुनिकैः वदन्ति 23.5, तत् अत्र मया न उपस्थापितः। यदि तद् अपि साधनीयं चेत् तदा अयमेव क्रमः तत्रापि घट्यते। अत्र किम्, अत्र चापमानस्य ज्यामानं प्राप्तम्। यदि ज्या अस्ति चेत्, ज्या अस्माकं पार्श्वे यदि ज्या अस्ति, ज्यामाने यदि चापस्य मानं साधनीयं, तदा तद् कथं साध्यते, तस्मिन् विषये अत्र अधुना उपस्थापनं मया क्रियते। अत्र सामान्यतया बहु सामान्यतया अत्र क्रमः अनुपाल्यते। स क्रमः बहु सामान्यतया अस्ति। यथा यथा अस्माभिः आगम्य हाँ जी, रिपुदमन जी, स्पष्टतया दृश्यते न वा? खरं गुरुदेव।
अच्छा, या इंसर्ट करें कैमरा? इंसर्ट कैमरा इंसर्ट करें क्या? स्क्रीन शेयर करें या ये दिख रहा है? दिख रहा है, ये साफ भी दिख रहा थोड़ा। है? जी साफ दिख रहा है, बस ये थोड़ा उसमें ब्लैक दिख रहा है? पोर्ट्रेट। तो ठीक है, दिख रहा है। अच्छा ठीक। अत्र पश्यन्तु, केवल पञ्चनिमेषेषु एतस्य साधनं भवति। अत्र अस्माकं पार्श्वे चापः अस्ति, ज्या अस्ति, पदं क्रान्तिज्यामानमस्ति। अत्र पदं क्रान्तिज्यामानम् अत्र लिखितः। पदं क्रान्तिज्यामानं सद्यैव अस्माभिः साधितः 1397 कला, 1397 कला, तदा तत् सप्तनवत्या सप्तनवत्याधिक त्रयोदशशतं कलात्मक परम क्रान्तिज्यामानम्। एतस्मिन् माने चापमानं किम् अस्ति तद् साधनीयम्। तदा एतस्मिन् संख्यायां किं क्रियते, तस्यैव विभागः। तदा तदा किं भवति, अत्र यदा चापात्मके माने पंचविंशत्याधिक द्विशतम् इत्यस्य भागः दीयते, तदा षड् चापः आयाति। परन्तु अत्र षष्ठी ज्या ज्या अत्र प्राप्यते, षष्ठी ज्या। यदा अत्र यदा अस्माभिः चाप चापमाने चापमाने यदि पंचविंशत्याधिक द्विशतम् इत्यस्य भागः दीयते चेत् तदा षष्ठी चापः तत्र प्राप्यते। परन्तु अत्र तथा नास्ति, अत्र षष्ठी ज्या एव अत्र प्राप्यते, यतोहि ज्या माने तस्य भागः दीयते तस्य, अतः षष्ठी ज्या अत्र प्राप्यते। स्पष्टतया न दृश्यते न? स्पष्टतया न दिख रहा साफ? दिख रहा है गुरु साहब। ओहो, घटाने में कुछ मुझे लगता है गलती हुई है।
अत्र पश्यन्तु। एतस्मिन् संख्यायाम् तर्हि यथा यस्य चापस्य मानम् अस्ति तद् मानं विशोधनीयम्। तद् मानं वर्तते 1315। षष्टिज्यायाः मानं वर्तते, अर्थात् षट् चापाः गताः। अत्र यथा अत्र तुट् यत्र अत्र पञ्चविंशत्याधिकद्विशतम् इत्यस्य विभागः दीयते, तदा षष्टिज्यामानमत्र नीयते। ज्यामानं, यतोहि ज्यामानम् अत्र वर्तते, ज्यामानम् अत्रापि लेखनीयम्। अतः ज्यामान मानस्य अन्तरं भवति 82 कलामितम्। अत्र 82 कलात्मकमानम् अत्र प्राप्तम्। 82 कलात्मक किम् अस्ति? एतदपि ज्यामानमस्ति। एतद् ज्यामानं कुत्र वर्तते? कुत्र एतस्य स्टेबिलिटी वर्तते? एतस्य स्टेबिलिटी वर्तते षष्ठी सप्तमी ज्यामानयोः अन्तरम्। षष्ठी ज्यामानमत्र अस्ति, सप्तमी ज्यामानमत्र अस्ति। तदा गतगम्य ज्यान्तरं किम् अस्ति? 1520 माइनस 1350। तदा एतावत् मानम् अस्ति षष्ठी सप्तमी ज्यामानयोः अन्तरम् एतावत्। अर्थात् एतावत् अत्र राशिकनुपातः विरुद्धः अस्ति। विरुद्धः नाम ततः परिवर्तनम् अस्ति अनयोः मध्ये। अत्र ज्या अस्ति, चापस्य मानं साधनीयम्। अतः किं राशिकनुपातः किमस्ति? गतगम्यान्तर ज्यान्तरे कलात्मक माने चापमानं वर्तते 225 कलामितम्। यतोहि चापः सर्वदा समानः एव भवति, समानः एव। तदा गतगम्यान्तर्जान्तरे 5+200 माने चापस्य मानं वर्तते एतावत्। तदा एक कलात्मक ज्यामाने किं चापः किं भवति? तदा तरराशिकनुपातस्य द्वितीयक्रमः अत्र उपस्थापितः। तदा एतावत् गतगम्यान्तरं 5+200 माने चापमानं भवति एतावत्। एक कलात्मके माने चापमानं भवति एतावत्। तदा 280 कलात्मक ज्यामाने चापमानं किम्? तदा 225 divided by 82 पुनः एक वारं पश्यन्तु। अत्र पश्यन्तु किं क्रियते। अत्र मया किं क्रियते? अत्र तरराशिकनुपातः
विरुद्ध त्रैराशिकनुपातः यथा क्रांतिमानं क्रांति कलात्मक चापमाने ज्यामानं साधनाय यह क्रमः अस्माभिः तत्र अनुपालनीयः, ततः विपरीत क्रमः अत्र उपस्थाप्यते। तदा तत्र किमासीत्, तत्र आसीत् ज्यामाने चापमाने ज्यामानम् अस्ति, तदा एक चापमाने किं, तदा यथा 90 चापमानम् अस्ति तदा तस्मिन् ज्यामानं किम् अस्ति, परन्तु अत्र त्रैराशिकनुपातः विरुद्ध अस्ति। अत्र ज्यामानम् अस्ति, चापमानं साधनीयम्। अतः ज्यामान साधनाय किं कर्तव्यं, तदा सर्वादौ ततः सन्निकषा यदमानम् अस्ति, यदमानं वर्तते, अत्र मानं वर्तते ज्यामानं 1397 कलामितम्। एतस्य सामीप्यं वर्तते, ततः किञ्चिदेव न्यूनं तदमानं वर्तते 15 अधिक 13। अतः अनयोः अन्तरं क्रियते। अनयोः अन्तरेण 82 कलात्मक ज्यामानं भवति। अतः एतस्मिन् ज्यामाने चापमानं किं, तस्य साधनम् अत्र अस्माभिः अनुपाल्यते। अतः त्रैराशिकनुपातः यः वर्तते, तदा तत्र किम् अस्ति, तत्र वर्तते 225 इत्यस्मिन् 205 इत्यस्य गुणनं भवति 46,125। एतावत् कालमानं 82 इत्यस्य विभागः अत्र दीयते। अत्र ददामः 46125। पुनः एकवारं पश्यतु। एतावत् माने अत्र त्रैराशिकनुपातः मया सम्यक् न उपस्थापितः। अत्र पश्यन्तु, एतस्मिन् 82 माने किम्, एतस्य गुणा क्रियते। तदा 225 इत्यस्मिन् 82 इत्यस्य गुणा क्रियते। यतोहि एकमाने किं, तदा 25+200 इत्यस्मिन् 5+200 इत्यस्य भागः, तदा त्रैराशिकनुपातः किमस्ति, 225 × 82 डिवाइडेड बाय 205। तदा गुणा यदि क्रियते चेत् तदा 18,450। तदा एतावत् संख्या वर्तते। तदा यदि एतस्य भागः दीयते चेत् तदा नववारं गच्छति। तदा 18,405। तदा 0 शेषः लभ्यते। अतः अग्रे न गच्छति, अतः 0 स्थाने 0 दातव्यम्। एतावत् कला। तदा 90 चाप प्राप्तम्। 90 चाप प्राप्तम्। तदा 82 ज्यामाने चापमानं भवति 90 कला चापः। अतः 60तमी ज्या वर्तते 15 अधिक 1300 कला। तर्हि एतस्मिन् चापः वर्तते 50 अधिक 13 कलामितम्। तदा सप्तमी ज्यामानाभ्यन्तरे सप्तमी ज्यामानाभ्यन्तरे 82 कला ज्यामाने चापः अस्ति। चापः वर्तते किं, चापः कः आयाति, 90। तदा संख्या भवति 1440, अर्थात
1397 कला ज्यामाने चापमानं किं स्यात् एतावत् एतद् भवति परम परम क्रांतिज्यामानं परम क्रांतिज्यामानं किं 1397 कलात्मकं परम क्रांतिमानं किं क्रांति चापमानं चापमानं किमस्ति 1440 कलात्मकं वा 24 अंशात्मकम् एतावत् परम क्रांतिज्यामानम्। अत्र चापमानद्वारा ज्यामानं कथं साध्यते तदपि अस्माभिः दृष्टः। तर्हि चापमानस्य आधारेण ज्यामानं कथं भवति तदपि अस्माभिः दृष्टः। तदा अत्र किं क्रियते अत्र पश्यन्तु एकवारं पुनः पश्यन्तु। यदि अस्माकं पार्श्वे ज्या अस्ति चाप साधनीयं तदा कथं चाप साध्यते तत् पश्यतु। अत्र पश्यन्तु अत्र चापः अस्ति, चापः नास्ति, अत्र ज्या अस्ति। ज्या किमस्ति अत्र ज्या अस्ति 97,300 चापमानम्। अत्र चापमानं ज्यामानम् अस्ति, ज्यामाने चापमानं साधनीयम्। तदा तस्य सन्निकषा 97,300 ज्यामानस्य समीपे ज्यामानं वर्तते 15+1300 कलामितं मानं। तद् मानं भवति षष्टिचापस्य षष्टिज्यामानं। तदा अनयोः अन्तरं क्रियते, यतोहि अत्र ज्या अस्ति अतः ज्यायाः एव अन्तरं क्रियते। तदा शेषत्वेन 82 लभ्यते, 82 ज्या। अत्र सप्तमी ज्या वर्तते विंशत्याधिक-1500, षष्ठी ज्या वर्तते 15अधिक-1300। तदा गतगम्य चापान्तरं वर्तते 5+200। अतः तरराशिकनुपातः अनुपाल्यते, तरराशिकनुपातः अत्र उपस्थाप्यते, तरराशिकनुपातः अत्र उपस्थाप्यते। स च कथम् उपस्थाप्यते तत्र पश्यतु। अत्र गतगाम्यान्तरजान्तरं भवति 5+200, तस्मिन् माने चापमानं भवति 25+200। एवमेव एककलात्मकमाने चापमानं किं तदपि अत्र ततः एव विभज्यते। 25+200 इत्यस्मिन् माने 5+200 इत्यस्य भागः। तदा 82 ज्यामाने चापमानं किं तस्य गुणः क्रियते। तदा तरराशिकनुपातः किं भवति 25+200 इत्यस्मिन् 82 इत्यस्य गुणः 5+200 इत्यस्य भागः। तदा अत्र भागः क्रियते। तदा गुणनफलं भवति 50+400 18,000 वर्तते, 18,450 इत्यस्मिन् 5 कला+200 इत्यस्य भागः दीयते। तदा 90 कला चापः आयते। तदा षष्टितमी ज्यामानं यथा अस्ति 15 कला अधिक
त्रयोदशशतं तस्मिन् माने शापस्य मानं भवति 50 अधिक त्रयोदशशतम्। अत्र सप्तमी सप्तमी जाभ्यन्तरे 82 कलामितं ज्यामानं भवति। तस्मिन् ज्यामाने चापमानं किं स्यात्? तदा 90 अस्माभिः प्राप्तः अनुपातेन। तदा 90 योजनीयम्। यथा 60 चापस्य मानम् अस्ति तस्मिन् माने 90 योजनीयम्। तदा भवति 40 अधिक 1400 कला चापस्य मानम्। ज्यामानं किम् अस्ति? ज्यामानं 60तमी चापस्य ज्यामानं 60तमी ज्यामानं वर्तते 15 कला अधिक त्रयोदशशतम्। तदा तस्मिन् माने सप्तमी चापाभ्यन्तरे 82 कलामानं भवति तद् योजनीयम्। तदा किं भवति? सप्तनवत्याधिक त्रयोदशशतं कलामितं ज्यामाने 40 अधिक 1400 चापमानं वर्तते कलात्मक। अत्र परम क्रांति ज्यामानमपि लिखितम्। परम क्रांति ज्यामानं भवति सप्तदन्दगुणिन्दवः। परम क्रांति चापस्य मानं भवति 40 1400। एवमेव प्रकारेण यदि चापमानमस्ति ज्यामानं साधनीयं तदा अयं क्रमः। चापमानमस्ति ज्यामानमस्ति चापमानं साधनीयं तदा अयं क्रमः यथा सद्येव मया उपस्थापितः। यदि यदि चापमानमस्ति ज्यामानं साध्यते चेत् तदा प्रथमः यः क्रमः मया उपस्थापितः स एव क्रमः अनुपालनीयः। एवमेव प्रकारेण चापस्य आधारेण ज्यामानं, ज्यायाः आधारेण चापस्य मानम् अस्माभिः प्राप्तुं शक्यते। अस्तु, यथा एतस्य बहु आवश्यकता अग्रे भविष्यति। बहु आवश्यकं वर्तते एतस्य ज्ञानम्। अनेनैव मया बहु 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 किमपि अत्र ये केऽपि विषयाः सूक्ष्मतया गृहीतव्याः, ते सर्वे एव विषयाः अत्र मया अत्र अनुपालिताः, यथा शास्त्रे उद्बोधिताः। अतः शास्त्रे यद् लिखितं तद् एकवारं पठामि। परमाप्कर्मज्जातु सप्तदन्दगुणेन्दवः तद्गुणा जातिरीजीवाप्तः तच्चापं क्रान्तिरुच्यते। तदा क्रान्तिमानम् अनेनैव प्रकारेण विद्यायाः तद्गुणा नाम यथा एतद्मानम् अस्ति एतस्मिन् यथा क्रान्तिज्यायाः मानमत्र भवति, क्रान्तिज्यायाः मानं भवति, परम क्रान्तिज्यायाः मानं भवति 97 त्रयोदशशतम्। एतस्मिन् माने ज्यायाः मानेन संगुण्य त्रिजीवायाः भागः दीयते। तदा तच्चापं क्रान्तिरुच्यते। तदा क्रान्तिमानं तत्र भवति। एतस्मिन् माने नाम यदि अत्र ज्या शब्दः अत्र लिखितः ज्या तद्गुणा ज्या नाम यथा अस्माभिः सप्तदन्दगुणिन्दवः प्राप्तः तस्मिन् माने ज्यामानस्य गुणनम्। अत्र ज्या शब्दः यथा लिखितः तस्य संकेतः अग्रिम श्लोके अस्माभिः प्राप्यते। अत्र यः अनुपातः अत्र उपस्थापितः तद्गुणा ज्यातिरीजीवाप्तः, त्रिजीवायाः मानं तु अस्माभिः श्रुतमेव। 38 कलामितं 3438 कलामितं मानं भवति। तद्मानं भवति त्रिज्यायाः मानम्। अतः श्वः चलामः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै
तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। अत्रैव विरम्यते।